ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् चतुर्थः स्कन्धः। अथ प्रथमोऽध्यायः। मैत्रेय उवाच। मनोस्तु शतरूपायां तिस्रः कन्याश्च जज्ञिरे। आकूतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः। आकूतिं रुचये प्रादादपि भ्रातृमतीं नृपः। पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः। प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत्। मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना। यस्तयोः पुरुषः साक्षाद् विष्णुर्यज्ञस्वरूपधृक्। या स्त्री सा दक्षिणा भूते रंसभूतानपायिनी। आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं। स्वायंभुवो मुदा युक्तो रुचिर्जग्राह दक्षिणां। तां कामयानां भगवानुवाह यजुषां पतिः। तुष्टायां तोषमापन्नो जनयद्वादशात्मजान्। तोषः प्रतोषः सन्तोषो भद्रः शान्तिरिडस्पतिः। इद्मः कविर्विभुः श्वहनः सुदेवो रोचनोद्विषट्। तुषिता नाम ते देवा आसन् स्वायंभुवान्तरे। मरीचिमिश्रा ऋषयो यज्ञः सुरगणेश्वरः। प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ। तत्पुत्रपौत्रनप्त्रीणा मनुवृत्तं तदन्तरं। देवहूतिमदात्तात कर्दमायात्मजां मनुः। तत्सम्बन्धे श्रुतप्रायं भवता गदतो मम। दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः। प्रायच्छद्यत्कृतः सर्गस्त्रिलोक्यां विततो महान्। याः कर्दमसुताः प्रोक्ता नवब्रह्मर्षिपत्न्यः। तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे। पत्नीमरीचेस्तु कला सुषुवे कर्दमात्मजा। कश्यपं पूर्णिमानं च ययोरापूरितं जगत्। पूर्णिमासूतविरजं विश्वगं च परं तप। देवकुल्यां हरेः पाद शौचाद्याभूत्सरिद्दिवः। अत्रेः पत्न्यनसूयात्रीन् जज्ञे सुयशसः सुतान्। दत्तं दुर्वाससं सोम मात्मेश ब्रह्मसम्भवान्। विदुर उवाच। अत्रेर्गृहे सुरश्रेष्ठाः स्थित्योत्पत्त्यन्तहेतवः। किञ्चिच्चिकीर्षवो जाता एतदाख्याहि मे गुरो। मैत्रेय उवाच। ब्रह्मणा नोदितः सृष्टा वक्त्रिर्ब्रह्मविदां वरः। सह पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः। तस्मिन् प्रसूनस्तबकपलाशाशोककानने। वार्भिस्त्रवद्भिरुद्घुष्टे निर्विन्ध्यायाः समन्ततः। प्राणायामेन संयम्य मनोवर्षशतं मुनिः। अतिष्ठदेकपादेन निर्द्वन्द्वो नीलभोजनः। शरणं तं प्रपद्येऽहं य एव जगदीश्वरः। प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन्। तप्यमानं त्रिभुवनं प्राणायामैधसाग्निना। निर्गतेन मुनेर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः। अप्सरो मुनिगन्धर्व सिद्धविद्याधरोरगैः। वितायमान यशसस्तदाश्रमपदं ययुः। तत्प्रादुर्भावसंयोग विद्योतितमना मुनिः। उत्तिष्ठन्नेकपादेन ददर्श विबुधर्षभान्। प्रणम्य दण्डवद्भूमा उपतस्थेर्हनाञ्जलिः। वृषहंस सुपर्णस्थान् स्वैः स्वैश्चिह्नैश्च चिह्नितान्।
कृपावलोकेन हसद्वदनेनोपलम्भितान् तद्रोचिषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवनं युञ्जन् नस्तावीत्संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्मविष्णुगिरिशाः प्रणतोऽस्म्यहं वस् तेभ्यः क एव भवतां म इहोपहूतः एको मयेह भगवान् विबुधप्रधानश्चित्तीकृतः प्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूरा ब्रूत प्रसीदत महानिह विस्मयो मे मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्याहुः श्लक्ष्णया वाचा प्रहस्य तं ऋषिं प्रभो देवा ऊचुः यथा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वै ध्यायति ते वयम् अथास्मदंसभूतास्ते आत्मजा लोकविश्रुताः भवितारोऽङ्गभद्रं ते विस्रप्स्यन्ति च ते यशः एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयोः सम्यग् दम्पत्योर्मिसतोस्ततः सोमो भूद्ब्रह्मणोऽंशेन दत्तो विष्णोस्तु योगवित् दुर्वासाः शङ्करस्यांशो निबोधाङ्गिरसः प्रजाः श्रद्धा त्वङ्गिरसः पत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तथा तत्पुत्रावपरावास्तां ख्यातौ स्वारोचिषेन्तरे उतथ्यो भगवान् साक्षाद् ब्रह्मिष्ठश्च बृहस्पतिः पुलस्त्यो जनयत्पत्न्या मगस्त्यं च हविर्भुवि सौन्यजन्मनि दहराग्निर्विस्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्त्विडविडासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रीन् सूतसतीसुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या वालखिल्यानसूयत ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्म तेजसा ऊर्जायां जज्ञिरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतो प्रधानास्ते सप्त ब्रह्मर्षयो मलाः चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बनो वसुभृद्यानो द्युमान् शक्त्यादयो परे चित्तिस्त्वथर्वणः पत्नी लेभे पुत्रं धृतव्रतं दध्यञ्चमस्वशिरसं भृगोर्वंशं निबोध मे भृगुः ख्यात्यां महाभागः पत्न्यां पुत्रान् जीजनत् धातारं च विधातारं श्रियं च भगवत्पराम् आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यां तयोरभवतां मृकण्डः प्राण एव च मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरामुनिः कविश्च भार्गवो यस्य भगवानुसनासुतः त एते मुनयः छत्तर्लोकान् सर्गैरभावयन् एष कर्दमदौहित्र सन्तानः कथितस्तव शृण्वतः श्रद्दधानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दक्ष उपयेमे ह्यजात्मजः तस्यां ससर्ज दुहित्रीः षोडशामललोचनाः त्रयोदशादाद्धर्माय तथैकामग्नये विभुः
पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छिदे श्रद्धा मैत्री दया शान्तिस्तुष्टिः पुष्टिः क्रियोन्नतिः बुद्धिर्मेधा तितिक्षा ह्रीर्मूर्तिर्धर्मस्य पत्न्यः श्रद्धा सुत शुभं मैत्री प्रसादमभयं दया शान्तिः सुखं मुदं तुष्टिः स्मयं पुष्टिरसूयत योगं क्रियोन्नतिर्दर्पमर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षा तु क्षेमं ह्रीः प्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिर्नरनारायणावृषि ययोर्जन्मन्यदो विश्वमभ्यनन्दत्सु निर्वृतं मनांसि ककुभो वाताः प्रसेदुः सरितोद्रयः दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो दिव्य आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपतस्थुरभीष्टवैः देवा ऊचुः यो मायया विरचितं निजयात्मनीदं खेरूपभेदमिव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणा ननुमेय तत्त्वः दृश्याददभ्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभीष्टुतौ लब्धावलोकैर्ययतो रर्चितौ गन्धमादनं ताविमं वै भगवतो हरेरंसा विहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरोद्वहौ स्वाहाभिमानिनश्चाग्ने रात्मजांस्त्रेण जीजनत् पावकं पवमानं च शुचिं च हुतभोजनं तेभ्योऽग्नयः समभवन् चत्वारिंशच्च पञ्च च त एवैकोनपञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणि यन्नामभिर्ब्रह्मवादिभिः आग्नेय्य इष्टयो यज्ञे निरूप्यन्तेऽग्नयस्तु ते अग्निस्वात्ता बर्हिषदः सौम्याः पितर आज्यपाः साग्नयो नग्नयस्तेषां पत्नीदाक्षायणी स्वधा तेभ्यो दधार कन्ये द्वे वयुनां धारिणीं स्वधा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्य प्रतिरूपे स्वे भवाया नागसेरुषा अप्रौढैवात्मनात्मानमजहाद्योगसंयुता ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेय संवादे प्रथमोत्सवः श्रीकृष्णार्पणमस्तु।